ब्रह्मा अखिलागम संसार श्री कृष्णाख्यम ब्रह्म ज्ञात्वा गोवर्धन सुधीर स्मृते यानि बोधि एतावत् पर्यन्तम् अस्माभिः यथार्थानुभवस्य यथार्थानुभवस्य च लक्षणं किञ्चिदिव ज्ञातं तत्र विशेषता प्रकारता नाम लक्षणे प्रविष्टयोः विशेषता प्रकारतयोः तत्र निरूप्य निरूपकभावः किमर्थम् अपेक्षते इति चिन्त्य इति तत्र विचार्यते पूर्वं रूप्यनिरूपकभावः यदा निवेश्यते तदा कथं लक्षणमासीत् इत्युक्तौ तद्वन्निष्ठविशेषतानिरूपकतन्निष्ठप्रकारतानिरूपकत्वं यदि तन्ननिवेश्यते तर्हि लक्षणं कथं भवति इत्युक्तौ तद्वन्निष्ठविशेषतानिरूपकत्वे सति तन्निष्ठप्रकारतानिरूपकत्वम् इति भवति इदानीम् आदौ एकत्र समन्वयः भवति कुत्र यत्र रजतं रजतत्वेन ज्ञातम् इदं रजतमिति प्रमात्मकं ज्ञातम् तत्र रजतत्ववद् रजतनिष्ठविशेषतानिरूपितरजतत्वनिष्ठप्रकारतानिरूपकत्वम् अस्ति तद्वदेव रजतत्ववन्त् रजतनिष्ठविशेषतानिरूपकत्वे सति रजतत्वनिष्ठप्रकारतानिरूपकत्वम् इति इदमपि अस्ति अयमंशः अवगतः वा अत्र सन्देहः अस्ति वा यथा वा रजतत्ववत् रजतनिष्ठविशेष चिन्मय नावगतो वा अवगतः महोदय अवगतः यथा वा इदं रजतमिति प्रमात्मकज्ञाने अस्ति इदानीम् एतैः आपत्तिः कुत्र दीयते रङ्गरजतयोः इमे रजतरङ्गे अत्रापि अस्ति इत्युच्यते रङ्गरजतयोः इमे रजतरङ्गे इत्यत्रापि अस्ति इत्युच्यते कथम् इति पश्यामः इदानीम् इदं रजतम् इत्यस्मिन् ज्ञाने किमस्ति इति अस्माभिरुक्तम् इदं रजतम् इत्यस्मिन् ज्ञाने परमात्मके किमस्ति इत्युक्तं रजतत्ववद् रजतनिष्ठविशेषतानिरूपकत्वं रजतत्वनिष्ठप्रकारतानिरूपकत्वम् इदमस्ति इति खलु उक्तम् अस्माभिः तत् इदानीम् अस्मिन् भ्रमे अस्मान् वा चिन्तनम् एवमेव इदं रङ्गम् इत्यपि परमात्मकं ज्ञानं स्वीकुर्मः किं ज्ञानम् इदं रङ्गम् तत्रापि किमस्ति रङ्गत्ववत् रङ्गनिष्ठविशेष्यतानिरूपकत्वे सति रङ्गत्वनिष्ठप्रकारतानिरूपकत्वम् इदं द्वयम् अवगतं वा इदं रजतम् इदं रङ्गम् इति प्रमात्मकज्ञाने किं किमस्ति रजतत्ववद् रजतनिष्ठविशेषतानिरूपकत्वं रजतत्वनिष्ठप्रकारतानिरूपकत्वं रङ्गत्ववद् रङ्गनिष्ठविशेषतानिरूपकत्वं रङ्गत्वनिष्ठप्रकारतानिरूपकत्वम् इदं दलचतुष्टयं ज्ञानद्वये अस्ति अयम् अंशः अवगतो वा आं महोदय अवगतः इदानीं यत् ज्ञानद्वये दलचतुष्टयमुक्तम् इदानीम् एकस्मिन् ज्ञाने इदं दलचतुष्टयम् अस्ति चेत् तत् प्रमात्मकं भवति वा भ्रमात्मकं भवति वा इति चेत् प्रमात्मकज्ञानद्वये यदि दलचतुष्टयम् अस्ति तर्हि तदेव दलचतुष्टयं यदि एकस्मिन् ज्ञाने अस्ति तर्हि तदपि प्रमेव स्यात् खलु एवं वा न वा प्रश्नः अवगतो नागतः इदानीम् इदं रङ्गम् इदं रजतमिति ज्ञानद्वयं पूर्वमुक्तं तत्र दलचतुष्टयमुक्तं किं रजतत्ववद् रजतनिष्ठविशेषतानिरूपकत्वम् एकं रजतत्वनिष्ठप्रकारतानिरूपकत्वं द्वितीयं रङ्गत्ववद् रङ्गनिष्ठविशेषतानिरूपकत्वं तृतीयं रङ्गत्वनिष्ठप्रकारतानिरूपकत्वं चतुर्थम् इदं दलचतुष्टयम् इदं रजतम् इदं रङ्गम् इति ज्ञानद्वये अस्ति अयम् अंशः अवगतो वा प्रकारता अपि अस्ति हा विशेष्यता अपि अस्ति विशेषतानिरूपकत्वं प्रकारता निरूपकत्वम् उभयमपि विभिन्न पृथक् ज्ञानयोः ज्ञानद्वये प्रमात्मकज्ञानद्वये अस्ति खलु तर्हि तद् ज्ञानद्वयं किं जातं प्रमात्मकं जातम् इदानीं मया किमुच्यते एकं ज्ञानमहं स्वीकरोमि तस्मिन् ज्ञाने अपि इदं दलचतुष्टयमस्ति चेत् तत् प्रमात्मकमेव स्यात् एवं खलु रङ्गनिष्ठविशेषतानिरूपकत्वं रङ्गत्वनिष्ठप्रकारतानिरूपकत्वं रजतनिष्ठविशेषतानिरूपकत्वं रजतत्वनिष्ठप्रकारतानिरूपकत्वं
इदं चतुष्टयम् अहं साधयामि। कुत्र परमात्मक ज्ञाने नास्ति, भ्रमात्मक ज्ञाने साधयामि। अत्र पश्यन्तु रजतनिष्ठ विशेषतानिरूपकत्वं, रजतत्वनिष्ठ प्रकारतानिरूपकत्वं, रंगनिष्ठ विशेषतानिरूपकत्वं, रंगत्वनिष्ठ प्रकारतानिरूपकत्वं। अस्ति वा न वा अस्मिन् ज्ञाने? अस्ति। अस्ति तर्हि इदमपि ज्ञानं प्रमात्मकमेव स्यात्। भवता लक्षणं कथमुक्तं? तद्वन्निष्ठ विशेषता निरूपकत्वं, तन्निष्ठ प्रकारता निरूपकत्वम्। अहं तच्छब्देन रजतत्वं स्वीकरोमि चेत् रजतं यदस्ति तत् रजतत्ववद् भवति वा न वा? अतः रजतत्ववद् रजतनिष्ठ विशेषता निरूपकत्वम् इदमागतम्। रजतत्वम् अत्र प्रकारः, रजतत्वनिष्ठ प्रकारता निरूपकत्वम् इदमपि अत्र आगतम्। एवमेव रङ्गस्थले रङ्गमपि रङ्गत्ववद् भवति वा न वा? भवति। रङ्गनिष्ठ विशेषतानिरूपकत्वं, रङ्गत्वनिष्ठ प्रकारतानि। तर्हि जलचतुष्टयमपि भ्रमात्मकज्ञानेऽपि अस्ति। इत्यतः किं जातं? भ्रमालक्षणस्य भ्रमाय भ्रमे अतिव्याप्ति। अवगतः वा चिन्मय? न महोदय। किं नावगतम्? जलचतुष्टयं भवति तथा तत्र तावत्पर्यन्तम् अवगतम्। इतोपि किं जलचतुष्टयमस्ति चेत् किं परमात्मकमेव स्यात् खलु? इदानीं लक्षणं कथमस्ति, परमालक्षणं कथमस्ति, यथार्थानुभवलक्षणं कथमस्ति, इदं लक्षणम् अस्मिन् ज्ञाने अस्ति वा न वा? इदं लक्षणम् अस्मिन् ज्ञाने अस्ति वा न वा? अस्ति। इदं कथमस्ति लक्षणं पश्यतु, तद्वन्निष्ठ विशेषतानिरूपकत्वं, तन्निष्ठ प्रकारतानिरूपकत्वं। अत्र तद्वत् नाम रङ्गत्ववत्, रङ्गनिष्ठ विशेषतानिरूपकत्वं, रङ्गत्वनिष्ठ प्रकारतानिरूपकत्वम्। अस्ति रजतत्ववद् रजतं, रजतनिष्ठ विशेषतानिरूपकत्वं, रजतत्वनिष्ठ प्रकारतानि। अस्ति वा न वा? अस्ति। अस्ति। अतः किं जातं? किन्तु इदं ज्ञानं किं भ्रमात्मकं ज्ञानम्। किमर्थं? रङ्गं रजतत्वेन अवगाहते, रजतं रङ्गत्वेन अवगाहते, खलु? अतः किं क्रियते? पूर्वोक्तरीत्या अत्र निरूपितत्वं योज्यते, विशेषता प्रकारतयोः। तर्हि तद्वन्निष्ठविशेषता निरूपिता या तन्निष्ठा प्रकारता, तन्निरूपकत्वम् इति भवति। तन्निरूपिता या विशेषता निरूपिता या प्रकारता, तादृशप्रकारता निरूपकत्वम् इति मया ज्ञानं मया क्रियते। तर्हि इदानीं तत् तत्र एवं निवेशते चेत् एवं भवति तज्ज्ञानं। रङ्गनिष्ठविशेष्यता निरूपिता रङ्गत्वनिष्ठप्रकारता नास्ति अस्मिन् ज्ञाने, रजतत्वनिष्ठप्रकारता अस्ति। एवं रजतनिष्ठविशेषता निरूपिता रङ्गत्वनिष्ठप्रकारता अस्ति, न तु रजतत्वनिष्ठा प्रकारता। यदि रजतनिष्ठविशेषता निरूपिता प्रकारता रजतत्वनिष्ठा भवति चेदेव तन्निरूपकं ज्ञानं प्रमात्मकं भवति। एवं खलु? रजते यदि रजतत्वं प्रकारः तदैव प्रमा, यदि रजते रङ्गत्वं प्रकारश्चेत् तत् सः तत् ज्ञानं भ्रमात्मकमेव। अवगतं वा? अतः एव आचार्य वदन्तु। अवगतम्। अवगतं खलु? अत एव अत्र तद्वन्निष्ठविशेष्यता निरूपिततन्निष्ठप्रकारता निरूपकत्वम् इति निवेश्यते, न तु तद्वन्निष्ठविशेष्यता निरूपकत्वे सति तन्निष्ठप्रकारता निरूपकत्वम् इति। अतः अत्र निरूप्यनिरूपकभावः विशेषताप्रकारतयोः निवेश्यते इत्युच्यते। तदेव ग्रन्थे कथमस्ति? ह
अन्यथा अन्यथा यथाश्रुते यथाश्रुतम नाम इदम यथाश्रुतम यथाश्रुतम नाम इदम किम तद्वन्निष्ठ विशेषता निरूपकत्वे सति तन्निष्ठ प्रकारता निरूपकत्वं यथाश्रुतम यथाश्रुते रंगरजतयोः इमे रजतरंगे इत्याकारक समूहालंबन भ्रमे अतिव्याप्ति समूहालंबन नाम किमित्युक्तम किमित्युक्तम अस्माभिः तदेव नाना मुख्य विशेषकं ज्ञानं समूहालंबनात्मकमित्युक्तम मुख्य विशेष्यं नाम किमपि किमित्यपि पूर्वमेव उक्तम् तथा च समूहालंबन समूहालंबने अतिव्याप्तिः भ्रमे अतिव्याप्तिः किमर्थं रजतत्ववद् विशेषत्वं पश्यन्तु रजतमस्ति रजतम रजतत्ववद् भवति अतः रजतत्ववद् विशेषकत्वे सति रजतत्ववद् विशेषकत्वं नाम रजतत्ववद् रजतनिष्ठ विशेषता निरूपकत्वे सति रजतत्वनिष्ठ प्रकारता निरूपकत्वम् अस्ति रजतत्व प्रकारकत्वयोः एवं रंगत्व रंगम रंगत्ववद् भवति रंगत्ववद् रंगनिष्ठ विशेषता निरूपकत्वे सति रंगत्वनिष्ठ प्रकारता निरूपकत्वयोः रंगत्ववद् विशेषकत्व रंगत्व प्रकारकत्वयोश्च सत्वात् उक्त निष्कर्षे तु उक्त निष्कर्ष नाम कः अयम् उक्त निष्कर्ष नाम तद्वन्निष्ठ विशेषता निरूपित तन्निष्ठ प्रकारता निरूपकत्वम् इत्ययम् भवति निष्कर्षः उक्त निष्कर्षे तु दर्शितभ्रमे नाति व्याप्ति किमर्थं दर्शितभ्रमे कथमस्ति एवमस्ति तद्ज्ञानस्य रंगांशे रजतत्वावगाहित्वेन रंगे रजतत्वम् अवगाहते अवगाहित्वेन रजतांशे रंगत्वावगाहित्वेन रजते रंगत्वम् अवगाहते अवगाहित्वेन च रजतत्व प्रकारतायाः रजतत्व प्रकारता किमस्ति कथमस्ति रजतत्व प्रकारतायाः रंगत्ववन्निष्ठ विशेषता निरूपितत्वेपि रंगत्ववद् रंगनिष्ठ विशेषता निरूपितत्वं यद्यपि रजतत्वनिष्ठ प्रकारतायां विद्यते एवमेव रंगत्वनिष्ठ प्रकारतायाः रंगत्वनिष्ठ प्रकारतायाः रजतत्ववद् रजतनिष्ठ विशेषता निरूपितत्वेपि रजतत्वप्रकारतायाः नाम रजतत्वनिष्ठायाः प्रकारता सा रजतत्ववद् रजतनिष्ठविशेषता निरूपिता न भवति रजतत्ववन्निष्ठविशेषता निरूपितत्व अभावात् एवं रङ्गत्वनिष्ठप्रकारतायाः रङ्गत्वप्रकारतायाः रङ्गत्ववद् रङ्गनिष्ठविशेषता निरूपितत्वाभावात् च अतः अयं निष्कर्षः अनुसर्तव्यः एवं रूपेण अत्र निष्कर्षः कर्तव्यः इति उच्यते पुनः एकवारं तत् किञ्चित् क्लेशकरं भवेन्नाम किन्तु पुनः पुनः तस्य एकवारं चिन्तनं कुर्वन्तु अत्र किमस्ति किं नास्ति सर्वं किं विशदीकृत्येव यथाशक्ति मया उक्तम् यावत् कर्तुं शक्यते विवरणं तावत् कृतं किमत्र अपेक्षितम् इत्युक्तौ किञ्चिदिव यत्नः अपेक्षते इतोपि यत्नः अपेक्षते एतदपेक्षया विवृत्य प्रायः वदन्ति वा न वा इति मम संशयः अस्ति किं सुब्रह्मण्य किं वदतु भवान् किमपि न ह्यस्तनपाकः अपि यूट्यूब् मध्ये स्थापयते इति प्रार्थयति स्थापयिष्यामि तर्हि एतावत्पर्यन्तं पुनः एकवारं सम्यक् चिन्तयं कुर्वन्तु तदा अयथार्थानुपवेशे पुनः निरूपनिरूपभावः निवेशनीयः इति यदि इदं सम्यक् अवगम्यते तर्हि तदपि सम्यक् अवगम्यते अस्य चिन्तनं सम्यक् कुर्वन्तु अवश्यं भवतु अत्रैव स्थापयामः